आरती श्री श्रीगुरुचरित्राची मूर्तित्रयगुणसारं निर्गुणविस्तारं षड्गुणपारावारं दुर्जनसंहारं भक्तिप्रियदातारं कल्पितपरिपारं मुनिजनमानसहारं निगमागमसारं जय देव जय देव जयदेव जयदेव जय वन्दे गुरुचरितं कृपया मानसदुरितं मामुद्धरतरितं जयदेव जयदेवं श्रीपाद श्रीवल्लभयति वरकृतकृत्यं नरहरभारतिलीलाब्रह्मादिस्तुत्यं कलिमलदाहकमङ्गलदायकफलनित्यं देहि मे पुस्तकमपि चित्यं जयदेव जयदेव जय देव जय देव वन्दे गुरुचरितं कृपया मानसदुरितं जय मामुद्धरत्वरितं जयदेव जयदेव भद्रतलिलासारं श्रुतिसकलाकारं काण्डत्रयविस्तारं प्रत्ययलघुकारं फलभारं कल्पितदातारं पठनामृतरसधारं भवभयपरिहारं जयदेव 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 वन्दे गुरुचरितं कृपया मानसदुरितं मामुर त्वरितं जयदेव जयदेव अघाधश्रीगुरुकरुणं भूहि चातरणं ज्ञानामृतरसभरणं दडजीवोद्भारणम् भक्त्या कृतमपि स्मरणं पापत्रयहरणं नियमाराधितमयि मामोक्ष श्रीवर्णं जयदेव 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 वन्दे गुरुचरितं कृपया मानसदुरितं मामूर्भरतरितं जयदेव जयदेव श्रीगुरुकरुणाकृत्यं सिद्धेश्वरगीतम् ंगाधरसूतमत नवनीत भावििकियकरलोकद्रेशेश वाचितसखहरिहरचि जय देव जय देव जय देव जय, देव, जय दे वंदे गुरुचरित कृपया मानसदुरीत मारित जय देव जय देव आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद